शतोद्यामगुम्। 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 हिरण्मयम्। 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 शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। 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 शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। शतोद्यामगुम् हिरण्मयम्। तेन ब्रह्मविदो वयम्। भूतं ब्रह्म पुनीमहे। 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 इन्द्रः सुनीति। इन्द्रः सुनीति। इन्द्रः सुनीति। सुनीति। इन्द्रः सुनीति। इन्द्रः सुनीति। सह मा पुनातु। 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 इन्द्रः सुनीति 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 सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। चतुर्द्यावगुं हिरण्मयम् तेन ब्रह्मविदो वयम्। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। शतोद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम्। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। चतुर्द्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम्। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। सोमस्वस्त्या। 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 वरुणः समीच्या। वरुणः समीच्या। वरुणः समीच्या। वरुणः समीच्या। वरुणः समीच्या। वरुणः समीच्या। सोमस्वस्त्या। सोमस्वस्त्या। स्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु माम्। जातवेदा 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 जातवेदा। मूर्जयन्त्या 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 पुनातु मूर्जयन्त्या पुनातु मूर्जयन्त्या पुनातु मूर्जयन्त्या पुनातु। जातवेदा मूर्जयन्त्या पुनातु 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 जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः भूर्भुवः सुवः भूर्भुवः सुवः भूर्भुवः सुवः भूर्भुवः सुवः। जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः सोमस्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु माम्। जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः सोमस्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु माम्। जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः सोमस्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु माम्। जातवेदा मूर्जयन्त्या पुनातु। भूर्भुवः सुवः शतोद्यामगुं हिरण्मयम्। शतोद्यामगुं। ब्रह्मविदो वयम्। तेन ब्रह्मविदो वयम्। पूतं ब्रह्म पुनीमहे। पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। इन्द्रः सुनीति सह मा पुनातु। सोमः स्वस्त्या वरुणः समीच्या। सोमः स्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु मा। यमो राजा प्रमृणाभिः पुनातु मा। जातवेदा मोर्जयन्त्या पुनातु। जातवेदा मोर्जयन्त्या पुनातु। भूर्भुवः सुवः। भूर्भुवः सुवः। शतोद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम्। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। सोमः स्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु मा। जातवेदा मोचयन्त्या पुनातु। भूर्भुवः सुवः। हिरण्यवर्णा शुचयः पावकाया सुजातः कश्यपोऽस्मिन्द्रः। अग्नय्या गर्भं दधिरे विरूपास्तान आपश्यग्स्योना भवन्तु। या सगुं राजा वरुणो याति मध्ये सत्यान्विते अवपश्यञ्जनानाम्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यग्स्योना भवन्तु। यासां देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्धन्ति शुक्रा स्तान आपश्यग्स्योना भवन्तु। शिवेन मा चक्षुषा पश्यदा पश्शिवया तनुवोपस्पृशतत्त्वचं मे। सर्वागुम् अग्निगुं रप्सुषदो हुवेवो मयि वर्चो बलमोजो निधत्ता। पवमानः सुवर्जनः। पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देवजनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवत। पवित्रेण पुनाहि मा। शुक्रेण देवदीयत। अग्ने क्रत्वा क्रतुगुम्रनो। यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा। ब्रह्मतेन मुनीमहे। उभाभ्यां देव सवितः। पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति दिव्यागात। यस्यै बह्वीस्तनुवो वीतपृष्ठाः। तया मतन्तः सदमाद्येषु। वयज्ञस्याम पतयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनादो। वातः प्राणेने शिरोमयो भूः। या वा पृथिवी पयसा पयोभिः। ऋतावरी यज्ञिये मा पुनीता। बृहद्भिः सवितस्त्रिभिः। वर्षिष्ठैर्देवमन्मभिः। अग्ने दक्षैः पुनाहि मा। येन देवा अपुनत। येनापो दिव्यङ्कषः। तेन। दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानीरध्येति। ऋषिभिः संवृतगुं रसम्। सर्वगुं सपूतमश्नाति। स्वदितं मातरिष्वना। पावमानीर्यो अध्येति। ऋषिभिः संवृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगुं सर्पे मधुदकम्। पावमानी स्वस्त्ययनीः। सुदुघा हि पयस्वतीः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। पावमानीर्दिशन्तु नः। इमं लोकमथो अमुम्। कामान् समर्थयन्तु नः। देवीर्देवैः समाभृताः। पावमानी स्वस्त्ययनीः। सुदुघा हि घृतश्च्युतः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम्। शतोद्यामगुं हिरण्मयम्। तेन ब्रह्मविदो वयम्। भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। सोमस्वस्त्य अरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु मा। जातवेदा मोचयन्त्या पुनातु। भूर्भुवः सुवः। ॐ शान्तिः शान्तिः शान्तिः। ॐ हिरण्यवर्णासु च यः पावकायासु जातः कश्यपो यास्विन्द्रः। अग्नया गर्भं दधिरे विरूपास्तान आपश्यस्य न भवन्तु। या सागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानान्। मधुश्च्युतः शुचयो याः पावकास्तान आपश्यस्य न भवन्तु। यासां देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति। या पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यस्य न भवन्तु। शिवेन मा चक्षुषा पश्यतापः शिवया तनुवो पस्पृशतत्त्वचं मे। सर्वागुम् अग्निगुं रप्सुषतो हुवे भो बहिवर्चो बलमोजो निधत्त। पवमानः सुवर्जनः। पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देवजनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवता। पवित्रेण पुनाहि मा। शुक्रेण देवदीद्यत। अग्ने क्रत्वा क्रतुगुम्रनो। यत्ते पवित्रमर्चिषि। अग्ने विततमन्तरा। ब्रह्म तेन पुनीमहे। उभाभ्यां देव सवितः। पवित्रेण सवेन च। इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात। यस्यै बह्वीस्तनुवो वीतपृष्ठाः। तया मदन्तः सधमाद्येषु। वयग्स्याम पदयोरयीणाम्। वैश्वानरो रश्मिभिर्मा पुनातु। पातः प्राणेने शिरो वयो भूः। ध्यावा पृथिवी पयसा पयोभिः। ऋतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रिभिः। वर्षिष्ठैर्देवमन्मभिः। अग्नै दक्षैः पुनाहिमा। येन देवा अपुनत। येनापो दिव्यङ्कषः। तेन दिव्येन ब्रह्मणा। इदं ब्रह्म पुनीमहे। यः पावमानिरद्येति। ऋषिभिः संहृतगुं रसम्। सर्वगुं सपूतमश्नाति। स्वदितं मातरिश्वना। पावमानीर्यो अद्येति। ऋषिभिः संहृतगुं रसम्। तस्मै सरस्वती दुहे। क्षीरगुं सर्पिर्मधूदकम्। पावमानी स्वस्त्ययनीः। सुदुघाहि पयस्वतीः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। पावमाने दिशन्तु नः। इमं लोकमथो अमुम्। कामान् समध्वयन्तु नः। देवी देवैः समामृताः। पावमानी स्वस्त्ययनीः। सुदुघाहि घृतश्च्युतः। ऋषिभिः संभृतो रसः। ब्राह्मणेष्वमृतगुं हितम्। येन देवाः पवित्रेण। आत्मानं पुनते सदा। तेन सहस्रधारेण। पावमान्यः पुनन्तु मा। राजापत्यं पवित्रम्। ततोद्यामगुं हिरण्मयम्। तेन ब्रह्मविदो वयम्। पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु। सोमस्वस्त्या वरुणः समीच्या। यमो राजा प्रमृणाभिः पुनातु मा। जातवेदा मोर्जयन्त्या पुनातु। भूर्भुवः सुवः। ॐ शान्तिः शान्तिः शान्तिः। हिरण्यवर्णा सुजयः पावकाया सुजातः कश्यपो यास्विन्द्रः। अग्नेया गर्भं दधिरे विरूपास्ता न आपश्यज्ञस्य न भवन्तु। या सागुं राजा वरुणो याति मध्ये सत्यां ऋते अपपश्यन् जनानाम्। मधुश्च्युतः शुचयो याः पावकास्ता न आपश्यज्ञस्य न भवन्तु। यासां देवादिविकृण्वन्ति भक्ष्यया अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं दयसोन्दन्ति शुक्रास्ता न आपश्यज्ञस्य न भवन्तु। शिवेन मा चक्षुषा पश्यता पश्शिवया तनुवोपस्पृशत्वचं मे। सर्वागुम् अग्निगुं प्रप्सुषतो हुवे भो मयि वर्चो बलमोजो निधत्त। पवमानः सुवर्जनः पवित्रेण विचर्षणिः। यः पोता स पुनातु मा। पुनन्तु मा देव जनाः। पुनन्तु मनवो धिया। पुनन्तु विश्व आयवः। जातवेदः पवित्रवद। पवित्रेण पुनाहिमा। शुक्रेण देवरीत्यद अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे। उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनरी देव्यागाद यस्यै बह्वीस्तनुवो वीतवृक्षाः तया मदन्तः सदमाज्येषु वयग्स्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मामुनादो वादः प्राणेने शिरोमयो भूः। या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीदा। बृहद्भिः सवितस्त्रिभिः वर्षिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा। येन देवा अपुनदा येनापो दिव्यङ्गजः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। यः पावमानिरज्येति ऋषिभिः संवृतगुम्रसम् सर्वगुं सभूतमश्नादि स्वदितं मातरिश्वना पावमानिर्यो अद्येति ऋषिभिः संवृतगुम्रसम् तस्मै सरस्वती दुहे। क्षीरगुं सर्पे मधोदकम् पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वदेः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानीर्दिशन्तु नः। इमं लोकमथो अमुम् कामान् समर्थयन्तु नः। देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्चुतः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा। राजापत्यं पवित्रम् शतोद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्य वरुणः समीक्ष्य यमो राजा प्रमृणाभिः पुनातु मा। जातवेदा मोचयन्त्या पुनातु भूर्भुवः सुवः।